अत चंद्रकवचम् ओमस्य श्रीचंद्रकवचस्तोत्र महामंत्रस्य गौतम ऋषिः अनुष्टुप् छन्दः सोमो देवता रं बीजं सं शक्तिः ओम कीलकम् मम सोमग्रह प्रसाद सिद्ध्यर्थे जपे विनियोगः करन्यासः वाम अंगुष्टाभ्याम नमः वीम तर्जनीभ्याम नमः वूम मध्यमाभ्याम नमः वायम अनामिकाभ्याम नमः वाम कनिष्ठिकाभ्याम नमः वह करतलकर पृष्ठाभ्याम नमः अंगन्यासः वाम हृदयाय नमः वीम शिरसे स्वाहा वूम शिकायै वशटे वायम कवचाय हुम वाम नेत्रत्रयाय वौषटे वह अस्त्राय फटे भूर्भुवस्सुवरोमिति दिग्बन्धः ध्यानम् सोमं द्विभुजपद्मं च मुक्ताभरणभूषणं श्वेतास्वरतमारूढं मेरुं चैव प्रदक्षिणं शुभ्रं चतुर्भुजं देवं केयूरमकुटोज्ज्वलं वासुदेवस्य नयनं शंकरस्य च भूषणं एवं ध्यात्वा जपे नित्यं चंद्रस्य कवचं मुधा अथ कवचं शशी पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चंद्रमः पातु श्रुतिं पातु कलात्मकः ग्राणं पक्षकरः पातु मुखं कुमुदबान्धवः सोमः करौतु मे पातु स्कन्धौ पातु सुधात्मकः ऊरु मे त्रिजनिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु पातु ऋषशलाञ्छनः मृगाङ्को जानुनी पातु जङ्घे पात्वमृताब्धिजः पादौ हिमकरः पातु पातु चन्द्रोऽखिलं वपुः अथ फलश्रुतिः एतद्धि कवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठे चुनुयाद्व्यापी सर्वत्र विजयी भवेत् इति श्री ब्रह्मवैवर्ते महापुराणे उत्तरकण्डे चंद्रकवचं संपूर्ण।